अस्ताब्जैरसिकेट पुस्तकसुधां कुम्भां कुशाद्रीं फलं खट्वाङ्गं फणिपूरं च ददतीं सर्वारिकरामहं श्रीमद्व्यालगिरावहेन्द्रनिलयं यष्टाङ्ग्रगुण्डद्वयं श्रीमद्वारकमौलिभोजदं श्रीभूमिनीलाण्डिं गोविन्दं नरेतनागहरणं द्रयित्यतापापहं वन्दे भक्तवरप्रदं स्मितमुखं श्रीवेङ्कटेशं विभुं करद्रुतकरवेणुं काञ्चनालङ्कृताङ्गं सुररिपुकृतशिक्षं भक्तलोकैकरक्षम् अभितजलधनीला रुक्मिणी सत्यभामा सहितमखिलगोपी वल्लभं देवदेवं नारायणं सकमलं सकलामरेन्द्रं वैखानसं मम गुरुं निगमागमेन्द्रं भृग्भद्रिकश्यपमरीचिमुखान्मुनीन्द्रान् सर्वानहं कुलगुरून् प्रणमामि मूर्ध्ना मन्दारमूले मदनाभिरामं बिम्बाधरे पूरितवेणुनादं गोगोपगोपीजनमध्यसंस्थं गोपं भजे गोकुलपूर्णचन्द्रम् एका भार्या प्रकृतिरचला चञ्चला च द्वितीया पुत्रोऽनङ्गो भुवनविजये दुर्मिदो निर्निवारः शेषस्यैयाः उदधिशयनं वाहनं वर्णकारिं स्मारं स्मारं स्वगृहचरितं दारुभूतो मुरारिम् श्रीमत्सुभाचल निवासिनमप्रमेजं श्रीभूषणादमखिरार्तिहरिन्दजालं श्रीमण्डृकेसरितनं भगवन्तमाद्यं श्रीपुष्टिकीर्तिदमहं शरणं